अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। प्रधानमंत्री नरेंद्र मोदी इटली देशस्य यात्रायां तत्र अभवत् तदीयं भृशं स्वागतम्। प्रधानमंत्री मोदी अद्य इटली देशस्य शीर्षनेतृत्वं सम्मिल्य कुर्यात् महत्त्वपूर्णेषु द्विपक्षस्तरीय प्रसंगेषु विमर्शम्। भारतीय रेल विभागस्य महनीया उपलब्धिः। ब्रॉड गेज नेटवर्क इत्येतस्य प्रतिशतं प्रायः 100 यावत् अभवत् विद्युतीकरणम्। यूरोपीय संघं ब्रिटेन संयुक्तराज्य अमेरिका देशौ च समेत्य नैकेषु प्रमुखदेशेषु शीर्षत्वं भजते तस्मिन् विषये भारतम्। पश्चिम बंगाल राज्ये अन्य पश्चिमवर्ती वर्गस्य आरक्षणम् आलक्ष्य बृहत्तमः पदक्षेपः। मुस्लिम समुदायाय प्रदीयमानं प्रतिशतं 10 आरक्षणम् अभवत् समाप्तम्। अधुना 66 संख्याकाः निम्नजातयः अन्य पश्चिमवर्ती वर्गस्य सूच्याम् अभवन् सम्मिलिताः। रशिया देशीयस्य राष्ट्रपतेः व्लादिमीर पुतिन इत्येतस्य चीन यात्रा तत्र असौ शिखर सम्मेलने भवेत् सम्मिलितः। डोनाल्ड ट्रम्प इत्येतस्य यात्रायाः अनन्तरं पुतिन इत्येतस्य यात्रा एषा विविधविषयान् आश्रित्य विशिष्टा। अपि च आर्सेनल इत्येतत् दलम् अभवत् प्रथितायाः पदकन्दुकक्रीडायाः प्रीमियर लीग इत्येतस्याः प्रतियोगितायाः विजयी दलम्। 22 वर्षेषु प्रथमवारं जिता प्रतियोगिता एतेन दलेन। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी साम्प्रतम् इटली देशे अस्ति, यत्र असौ अद्य इटली देशस्य शीर्षनेतृत्वं सम्मिल्य महत्त्वपूर्णद्विपक्षस्तरीय प्रकरणेषु विमर्शं कुर्यात्। प्रधानमंत्री अद्य इटली देशस्य स्वसमकक्षां जॉर्जिया मेलोनी इत्येताम् अथ राष्ट्रपतिं सर्जियो मट्टरेला इत्येतं च सम्मिलेत्। एतदवधौ देशद्वयमध्ये सहयोगसंवर्धनप्रकारेषु विशिष्य चर्चा स्यात् इति सबलम् अनुमीयमानम्। इटली देशस्य राजधान्यां नाम रोमनगर्यां प्रधानमन्त्रिणः स्वागतक्रमे वाराणस्याः आरेखचित्रं सर्वेषाम् आकर्षणकेन्द्रत्वम् अभजत। वस्तुतः आरेखचित्रमेतत् प्रसिद्धकलाकारेण गियाम पाओलो टोमासेटी इत्येतेन निर्मितमस्ति। एतस्मिन् चित्रविशेषे वाराणस्याः समग्रम् आत्मतत्त्वं दर्शितमस्ति। भारतीय रेल विभागेन महनीया उपलब्धिः समर्जिता अस्ति। अवधातव्यमस्ति यत् ऐषमः मार्चमासं यावत् ब्रॉड गेज नेटवर्क इत्येतस्य प्रतिशतं प्रायः 100 यावत् रेलवे इत्येतस्य विद्युतीकरणम् अभवत्। एतस्मिन् विषये भारतं यूरोपीय संघं ब्रिटेन संयुक्तराज्य अमेरिका देशौ च समेत्य अन्येषु अपि अनेकेषु देशेषु शीर्षत्वं भजते। केन्द्रीय गृहमंत्री अमित शाहः छत्तीसगढ़ राज्यस्य प्रवासावधौ मध्यक्षेत्रीय परिषदः 26तमस्य उपवेशनस्य ह्यः अध्यक्षताम् अकरोत्। एतस्मिन् उपवेशने उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः, मध्यप्रदेशस्य मुख्यमंत्री मोहन यादवः, उत्तराखंड राज्यस्य मुख्यमंत्री पुष्कर सिंह धामी इत्यसौ अथ छत्तीसगढ़ राज्यस्य मुख्यमंत्री विष्णुदेव सायः अपि समुपस्थिताः अभवन्। संजाते उपवेशने तस्मिन् विभिन्नक्षेत्रगतसम्बद्धेषु पारस्परिकहितपरकेषु विषयेषु चर्चा अभवत्। तावत् राज्यानां मिथः सहयोग संवर्धन पोषण शिक्षा स्वास्थ्यसेवा इत्यादिषु क्षेत्रेषु विशेषावधानं प्रदत्तं गतम्। अग्रिममासस्य 21 दिनाङ्के पुनरपि अनुष्ठीयमानायाः नीट यूजी इत्येतस्याः परीक्षायाः पुनरपि समायोजनसन्नद्धता विषये केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः उच्चस्तरीयं समीक्षोपवेशनं ह्यः विहितवान्। तेन सम्बद्धेभ्यः अधिकारिभ्यः कठोर सुरक्षा पुरस्सरं पुनः परीक्षा समायोजनस्य सुरक्षित सुचारु त्रुटिरहित सम्पादनाय निर्देशाः प्रदत्ताः। समीक्षोपवेशनस्य अध्यक्षं निर्वहन् धर्मेन्द्र प्रधानः अवदत् यत् पूर्वम् अनुष्ठितायाः परीक्षायाः प्रक्रियाक्रमे दृष्टाः सर्वाः त्रुटयः सम्यक् प्रकारेण निवारणीयाः।
येन परीक्षासमायोजनस्य पूर्णतः शुचिता पारदर्शिता च सुनिश्चिते स्याताम्। धर्मेन्द्र प्रधानः विशिष्य निर्दिष्टवान् यत् परीक्षाकेन्द्रेषु सुरक्षादिविषये न कथमपि शैथिल्यं विधेयम् अथ छात्रेभ्यः सर्वविधसौविध्यव्यवस्थापनं भवेदित्यपि दृढतया अवधेयम् इति। अवधातव्यमस्ति यत् एतस्य मासस्य तृतीयदिनाङ्के जातायां परीक्षायां राष्ट्रियपरीक्षणाभिकरणेन अनियमिततारोपानालक्ष्य सम्बद्धा परीक्षा एव निरस्ता आसीत्। धर्मेन्द्र प्रधानः उक्तवान् यत् अनियमितातिथिकं दृष्ट्वा आगामिवर्षात् प्रवेशपरीक्षा एषा पूर्णतः सङ्गणकाधृता स्यात् इति। पश्चिमबङ्गालराज्ये मुख्यमन्त्रिणः शुभेन्दु अधिकारी इत्येतस्य नेतृत्वे राज्यप्रशासनेन अन्यपश्चिमवर्तिवर्गस्य आरक्षणव्यवस्थामालक्ष्य बृहत्तमः पदक्षेपः समुत्थापितः अस्ति। मुस्लिमसमुदायाय प्रदीयमानं प्रतिशतं दशमितम् आरक्षणम् अत्र तत्र वस्तुतः समाप्तम् अभवत्। अधुना 66 संख्याकाः निम्नजातयः अन्यपश्चिमवर्तिवर्गस्य सूच्यां सम्मिलिताः अभवन् इति अवधातव्यतथ्यम्। कोलकातानगरस्य आर्जिकर इत्येतस्मिन् चिकित्सालये दुष्कर्मणः पश्चात् हत्यायाः प्रकरणे महनीयं पदक्षेपं समुत्थापयत् पश्चिमबङ्गालराज्यस्य भाजपा इत्येतद्दलीयं प्रशासनं प्रवर्तननिदेशालयाय आर्जिकर चिकित्सकीयमहाविद्यालयस्य तात्कालिक प्रधानाचार्यस्य संदीप घोषस्य विरुद्धं विधिगतकार्याचरणं विधातुम् अनुमतिं प्रदत्तवत्। एतां सूचनां राज्यस्य मुख्यमन्त्री शुभेन्दुः अधिकारी स्वीये एक्स इत्याख्ये सामाजिकान्तर्जालपटले प्रकाशितवान्। तत्र असौ लिखितवान् यत् एषः महान् अथ सम्यक् परिवर्तनपरः पदक्षेपः अस्ति इति। असौ परिचारिकायाः अभया इत्येतस्याः दोषिभ्यः अभिज्ञापनपुरस्सरं कठोरदण्डप्रदानस्य स्वसङ्कल्पं पुनरपि अभिव्यक्तवान्। एतस्मिन् क्रमे सम्बद्धारक्षाधिकारिणां निलम्बनेन समं विभागीयान्वेषणमपि यथापूर्वं समारब्धम् इति विशेषतः अवधातव्यतथ्यम्। तावत् मुख्यमन्त्रिणा एतस्य प्रकरणस्य समग्रान्वेषणार्थम् अथ पूर्वमुख्यमन्त्रिपदासीनायाः ममता बनर्जी इत्येतस्याः भूमिकायाः समीक्षार्थमपि विशेषादेशः प्रदत्तः अस्ति इति अवधातव्यम्। पश्चिमबङ्गालराज्ये शुभेन्दु अधिकारी इत्येतस्य नवीनप्रशासनेन राज्यस्य ग्रामीणक्षेत्रेषु नालिकाया जलस्य उपलब्ध्यर्थं तीव्रां गतिम् आनेतुं केन्द्रप्रशासनेन समं सहमतिज्ञापनपत्रे सद्यः एव हस्ताक्षरणं सम्पादितम्। राज्यस्य गृहेषु विद्यालयेषु अथ प्राङ्गणनिभालनकेन्द्रेषु स्वच्छपेयजलस्य त्वरितापूर्तेः सुनिश्चितीकरणं तावत् एतस्याः सहमतेः उद्देश्यभूतम् इति अवधेयास्पदम्। वस्तुतः एतस्याः महत्त्वपूर्णायाः सहमतेः अन्तर्गतं जल जीवन मिशन 2.0 इत्येतस्य अभियानस्य क्रियान्वयनार्थं केन्द्रप्रशासनपक्षतः धनराशिः आवण्टितः भवेत्। एतस्मिन् अवसरे राज्यस्य नवमुख्यमन्त्री शुभेन्दुः अधिकारी अकथयत् यत् केन्द्रराज्यान्तर्वर्तिनी प्रशासने सम्मिल्य विकासकार्याणि विधातुं सन्नद्धे स्तः इति। पश्चिम बंगाल प्रशासनान्तर्वर्ती मंत्री दिलीप घोषः तृणमूल कांग्रेस इत्येतस्य दलस्य प्रमुखां राज्यस्य पूर्वमुख्यमन्त्रिपदासीनां ममता बनर्जी इत्येतामालक्ष्य वाचा कठोरप्रहारम् अचिरमेव विहितवान्। तेन पश्चिमबङ्गालराज्ये तृणमूल कांग्रेस इत्येतस्य प्रशासनावधिकीं विधिव्यवस्थाम् आक्षिप्य प्रोक्तं यत् तात्कालिकं प्रशासनं तु राज्ये अवैधप्रवेशकान् संरक्षितवत्, येन पश्चिमबङ्गालराज्यस्य मूलसंस्कृतिः एव नष्टा भ्रष्टा इव जाता। तेन हावड़ा रेलस्थानकं समेत्य राज्यस्य अन्येषां रेलस्थानकानां दुर्दशामपि निरूप्य यात्रिकैः सततम् अनुभूयमानस्य असौविध्यस्य विषये जनता जागरिता। बार बार हम बोलते हैं कि बंगाल का हालत जम्मू कश्मीर से भी खराब है, पता चल रहा है, लेकिन भूल जाना चाहिए, नहीं भूलना चाहिए कि सरकार बदल गया है, कल्चर बदल गया है। वही साक्षात जहाँ रामनवमी में किसी बस में एक और ओंकार का झंडा था उसको उतार दिया गया, ये हम भूले नहीं हैं, सबका हिसाब होगा। बंगाल का कल्चर है क्या, जहाँ कहाँ बाजार लगा देना, लोगों को घुसपैठियों को बैठा देना, उन्होंने कल्चर को खराब किया है, इसको सुधार रहे हैं। उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः मुख्यमंत्री आवासे मन्त्रिमण्डलस्य विस्तारस्य अनन्तरं नवीनस्य मन्त्रिमण्डलस्य प्रथम समुपवेशनस्य अध्यक्षताम्
सद्यः एव विहितवान्। एतस्मिन् विशिष्टसमुपवेशने राज्यस्य विकासजनहितसम्बद्धेषु अनेकविशिष्टप्रस्तावेषु चर्चा समभवत्। अनेन सहैव मुख्यमन्त्री योगी आदित्यनाथः समस्तमन्त्रिणः पारदर्शितया ऋजुतया च सह जनतायै कार्यं विधातुं निर्देशान् ख्यापितवान्। एतस्मिन् प्रसङ्गे उत्तरप्रदेशस्य उपमुख्यमन्त्री ब्रजेश पाठकः उक्तवान् यत् मन्त्रिमण्डलीयं समुपवेशनं सम्यक्तया अभवत्। अस्माभिः प्रदेशविकासाय तत्र चर्चा विहिता इति। कैबिनेट बैठक बहुत अच्छी हुई। 20 से लगभग प्रस्ताव थे। सब पे हम लोगों ने प्रदेश के सुदृढ़ विकास के लिए बात किया है और इसको पास करके प्रदेश के विकास की प्रतिबद्धता और 27 में प्रचंड बहुमत से जनता का आशीर्वाद फिर मिलेगा। देशे इन्धनसुरक्षापूर्वकं पर्यावरणसंरक्षणार्थं प्रधानमन्त्रिणा नरेन्द्रमोदिना विहितायाः अभ्यर्थनायाः अनुगुणं बहुभिः सततम् आचर्यमाणमस्ति। एतस्यामेव शृङ्खलायां भाजपा इति तद्दलीयः सांसदः मनोज तिवारी इत्यसौ सेवातीर्थमेट्रो स्थानकं गन्तुम् ईवी ऑटो इत्येतस्य प्रयोगं सद्यः एव विहितवान्। एतस्मिन् वाहने आरोहणसहकृते यात्राक्रमे तेन प्रधानमन्त्रिणः नरेन्द्रमोदिनः दूरदर्शितायाः भृशं प्रशंसा विहिता। तेन सहैव उक्तं यत् देशस्य प्रत्येकं नागरिकः प्रधानमन्त्रिणः मोदिनः एकैकमपि पर्यावरणानुकूलपदक्षेपम् आलक्ष्य पूर्णतः समर्पितः अस्ति इति। हमारे देश के यशस्वी प्रधानमंत्री जी, उनकी हर इनिशिएटिव जो उसको मानेगा उसके लिए देशभक्ति है। हम देश सेवा करने के ये अलग अलग उपक्रम हैं। ईंधन बचाना भी एक बहुत बड़ी देशभक्ति है। इसलिए आज हम लोगों ने मेट्रो की सवारी तो हम कर ही रहे हैं, लेकिन साथ में ऑटो पूल किया है। एक ही ऑटो में दो लोग बैठ के आए हैं और हम समझते हैं कि आज जो हम धन्यवाद करने जा रहे हैं लोगों का, क्योंकि पब्लिक ने ऐसा करना शुरू कर दिया है। उत्तर मध्य दिग्वर्तिनि भारते उष्णतायाः प्रकोपः सततं वर्धमानः अस्ति। एतां स्थितिमन्वीक्ष्य ऋतुविज्ञानविभागेन मे मासस्य 24 दिनाङ्कं यावत् दिल्ली, पञ्जाब, हरियाणा, राजस्थान राज्येषु उष्णताधिक्यार्थं सञ्चेतना प्रकाशिता अस्ति। एतेन सममेव उत्तर-पश्चिमदिग्वर्तिने अथ मध्यवर्तिने च भारतभूभागाभ्यामपि आगामिभ्यः 6 दिवसेभ्यः निदागलहर्याः सञ्चेतना प्रख्यापिता अस्ति। ऋतुविज्ञानविभागेन तावत् उत्तरप्रदेश, मध्यप्रदेश, विदर्भक्षेत्रेभ्यः नारङ्गवर्णपरा सञ्चेतना घोषिता अस्ति। एतेषु राज्येषु अधिकतमतापमाने प्रायः सप्ताहं यावत् डिग्री सेल्सियस् इति परिमितिसन्दर्भे 2-3 वृद्धिः अनुभूता भवेत् इति आकल्यमानमस्ति। रशियादेशीयस्य राष्ट्रपतेः व्लादिमीर् पुतिन् इत्येतस्य चीनयात्रा सम्प्रवर्तते। तत्र असौ शिखरसम्मेलने सम्मिलितः भवेत्। डोनाल्ड ट्रम्प इत्येतस्य यात्रायाः अनन्तरं वस्तुतः पुतिन् इत्येतस्य यात्रा एषा विविधविषयान् आश्रित्य विशिष्टा प्रोच्यमाना अस्ति। क्रीडावार्तासु आर्सेनल् इत्येतत् दलम् अभवत् प्रथितायाः पदकन्दुकक्रीडायाः प्रीमियर लीग इत्येतस्याः प्रतियोगितायाः विजयी दलम्। ध्यातव्यमस्ति यत् 22 वर्षेषु प्रथमवारम् एतेन दलेन एषा प्रतियोगिता विजिता अस्ति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।